ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरिवन्तोऽष्टुयमानोऽप्यगुणोऽपि विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वैदिकी प्रक्रिया इति प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तत्र तृतीयस्य पाठस्य अन्तिमः पाठः अस्माकं क्रमे सप्तमः पाठः प्रवृत्तः अभूत्। अत्र अस्मिन् पाठे अस्माभिः सर्वादौ सूत्रं विगतपाठे यद् आरब्धमासीत् तुमर्थे सेसेन सेकसेन कसे इत्यादि तत्र अवशिष्टानि उदाहरणानि दृष्टानि। कथ्यै कथ्यैन् इत्यनयोः प्रत्ययोः तत्र उदाहरणम् आहुवध्यै इति साधितं। पक्षे नाम नित्स्वरः भवति इति विशेषः भवति इति उक्तं। शध्यै इत्यस्य उदाहरणं दृष्टं। राधसः सः मादयध्यै। शध्यैन् इत्यस्य प्रत्ययस्य उदाहरणं दृष्टं। वायवे पिबध्यै। तवै इत्यस्य दातवा उ इति पठितं। तवेङ् इत्यस्य सूतवे। तवेन् इत्यस्य च कर्तवे इति उदाहरणं दृष्टं। ततः अग्रिमं सूत्रमस्माभिः पठितं। प्रयैरोहिष्यै अव्यथिष्यै इति। एते त्रयः शब्दाः तुमर्थे निपात्यन्ते इति अर्थः ज्ञातः। क्रमशः प्रयातुं, रोढुम्, अव्यथितुम् इति अर्थाः भवन्ति इति तत्र मूले एव उक्तं दृष्टं। ततः सूत्रमग्रे पठितं। दृशे विख्ये च द्रष्टुं विख्यातुमित्यर्थः। नाम सूत्रद्वयम् एतत् के प्रत्ययान्ततया निपात्यते। ततः अग्रे सूत्रं पठितं। शकिणमुल्कमुलौ। शक्नोतौ उपपदे तुमर्थे एतौ स्तः नाम एतौ प्रत्ययौ भवतः इति अर्थः दृष्टः। विभाजं नाशकत्। विभाजमिति एकं रूपमत्र साधितम्। अपलुपं नाशकत्। अपलुपं च अत्र अन्यत् कमुलन्तं रूपं साधितं। ततः तत्र अग्रे अग्रिमं सूत्रम् अस्माभिः पठितम्। ईश्वरे तोऽसुन्कसुनौ इति। अस्य सूत्रस्य अर्थः दृष्टः। यत् तत्र ईश्वरे उपपदे सति ईश्वरशब्दे उपपदे धातोः तोऽसुन्कसुनौ इत्येतौ प्रत्ययौ भवतः। ईश्वरो विचरितोः, ईश्वरो विलिखः इति उदाहरणद्वयम् अत्र साधितम्। विचरितुं विलेखितुम् इति च अर्थः भवति इति तत्र दृष्टं। ततः अग्रिमं सूत्रं पठितं। कृत्यार्थे तवै केन् केन्यत्वनः। कृत्यार्थे तवै केन् केन्य त्वन त्वन् एते प्रत्ययाः भवन्ति इत्युक्तं। क्रमशः न म्लेच्छितवै इति तवै प्रत्ययस्य उदाहरणं दृष्टम्। अवगाहे इति केन् प्रत्ययस्य उदाहरणं दृष्टं। दिदृक्षेण्यः इति केन्यप्रत्ययस्य उदाहरणं दृष्टं। कर्त्वं भूर्यस्पष्टकर्त्वम् इति त्वन् प्रत्ययस्य च उदाहरणम् अस्माभिः दृष्टं। ततः अवचक्षे च इति अग्रिमं सूत्रं पठितं। रिपुणा नावचक्षे अवख्यातव्यमित्यर्थः इति तत्र पठितं। नाम इति उदाहरणं साधितं। नाम अवचक्षे इति अयं शब्दः प्रकृते के प्रत्ययान्तः निपात्यते इति भावः। तदनन्तरम् अस्माभिः अग्रिमं सूत्रं पठितं। भावलक्षणे स्थेण् क्रियवदिचरि हुतमिजनिभ्यस्तो सुन् इति। भावलक्षणे अर्थे गम्यमाने धातोः तुमर्थे एते प्रत्ययाः भवन्ति इति अस्य सूत्रस्य अस्माभिः अर्थः दृष्टः।
ततः आसंस्थातोः सीदन्ति, आसंस्थातोः इति उदाहरणं। तस्य नाम अस्य वाक्यस्य आसमाप्तेः सीदन्ति इति अर्थः भवति इत्युक्तं। ततः उदेतोः, अपकर्तोः, प्रवदितोः, प्रचरितोः, होतोः, आतमितोः, इमानि च उदाहरणानि दृष्टानि। कामम् आविजनितोः सम्भवामः इति वेदस्य उदाहरणं, वेदे प्रयुक्तम् उदाहरणं। वैदिकानि एव उदाहरणानि सर्वाणि भवन्ति, नाम जनधातोः सम्बद्धम् उदाहरणमिदम् उक्तम्। एवं भावलक्षणं नाम क्रियायाः समाप्त्यर्थः अत्र विवक्षितः भवति। अतः एव तत्र अर्थकरणसमये आसमाप्तेः सीदन्ति इति तत्र पञ्चमी श्रूयते। एवमेव व्याख्यात्रापि तत्र गमनात् इत्यर्थः विसृपः इत्यस्य कृतः तत्र कथमयम् अर्थः आगतः इति मया शङ्कितमासीत् खलु। अतः सः विषयः मया अधुना स्मृतः भवतु। अन्ते सूत्रं पठितं सृपुधृतोः कसुन् भावलक्षणे इत्येव नाम सृपुधातोः तृतुधातोः च कसुन् इति प्रत्ययः भवति। पुरा क्रूरस्य विसृपो विरप्सिन् पुरा जतृभ्य आतृदः इति उदाहरणद्वयम् अस्माभिः तत्र साधितम्। ततः एवं गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः आसन्। आसमाप्तेरिति सम्पूर्वो हि तिष्ठति हि समाप्तौ रूढः सन्तिष्ठते पिण्डपितृयज्ञ इत्यादौ तथा दर्शनात् आतमितोरिति तमुग्लानौ सृपितृतोः सृप्लुगतौ उत्तृदिर्हिंसानादरयोः भावलक्षणे अर्थे वर्तमानयोः सृपितृतोस्तुमर्थे कसुन् विसृप इति गमनादित्यर्थः इति तृतीयोऽध्यायः। एतावत्पर्यन्तः व्याख्याभागश्च अस्माभिः अयं पठितः। अयम् एतावान् विशेषः गते पाठे अस्मत्क्रमे प्रवृत्तः। वैदिकीप्रक्रियायाः तृतीयस्य अध्यायस्य अन्तिमः सप्तमः एषः पाठः अस्माकं क्रमे प्रवृत्तः। अधुना तावत् वैदिकीप्रक्रिया इति प्रकरणे चतुर्थस्य अध्यायस्य आरम्भः भवति अस्माकं क्रमे च। तस्य चतुर्थस्य अध्यायस्य प्रथमः पाठः अयम् आरब्धः भवति। तर्हि अग्रिमं नाम सूत्रं यद्वर्तते तद्वयं पठामः। चतुर्थस्य पादस्य प्रथमस्य अध्यायस्य 31 सूत्रं भवति। स्त्रीप्रत्ययप्रकरणं तत्र भवति इति वयं जानीमः। तत्सम्बद्धमेव सूत्रमग्रे पठ्यमानं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते रात्रेश्चाजसौ इति। अत्र रात्रेः इति रात्रीति शब्दस्य पञ्चम्यन्तं पदं भवति। पञ्चमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। अजसौ इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। प्रकृते सङ्ख्याव्ययादेर्ङीप् इति सूत्रात् ङीप् इत्यनुवर्तते। नित्यं संज्ञाच्छन्दसोः इत्यतः संज्ञाच्छन्दसोः इति च अनुवर्तते। ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् एते अधिकाराः अत्र अनुवर्तन्ते। ततः विग्रहः उच्यमानः वर्तते व्याख्यात्रा नजसिः अजसिः तस्मिन् इति। न जसिः अजसिः तस्मिन् अजसौ इत्यस्य विग्रहः उच्यमानः वर्तते। नैतत्पुरुषसमासः च अत्र अस्ति। इकारः उच्चारणार्थः क्व जसि इत्यत्र आहौ प्रभूतादिभ्यः इतिवत्। नाम अत्र यथा आहि इत्यत्र इकारः उच्चारणार्थकः वर्तते तद्वत् प्रकृतेपि इकारः उच्चारणार्थः वर्तते इति
कथयति ग्रन्थकारः। छन्दसि इति मूलसूत्रार्थः द्रष्टव्यः। रात्रिशब्दात् ङीप् स्यात् अजस् विषये छन्दसि, नाम जस् विषयेन, रात्रिशब्दात् ङीप् प्रत्ययः जस् विषयेन अजस् विषये, एवं खलु। छन्दसि कथयति, छन्दसि संज्ञा छन्दसोः इत्यतः तदनुवृत्तेः इत्युक्तं खलु पूर्वम्, अतः तदपि अत्र द्रष्टव्यम्। अग्रे कथयति ननु तिमिरपटैरवगुण्ठिता रात्र्यः इति प्रयोगो न स्यात्। वा न वा? लौकिकः प्रयोगः इति चिन्तयामि। रात्र्यः, यतः तत्र कथं रात्र्यः इति विधीयते, तत्र तु अयं प्रयोगः एव न खलु स्यात्। यतः छन्दसि अयं विषयः उच्यमानः अस्ति, तर्हि लोके तु रात्रि इति शब्दः खलु स्यात्। तथा चेत् मतिशब्दवत् मतयः इति यथा भवति बहुवचने, तद्वत् रात्रयः इति खलु स्यात्। रात्र्यः इति कथम् इति पक्षः उद्भावितः। समीचीनं। तत्र कथयति आम्, छन्दसि इत्युच्यते, नाम प्रकृते छन्दसि इति उच्यमानमस्ति खलु, अतः अयं पक्षः उत्तिष्ठति। न चेदञ्छन्दः, नाम तिमिरपटैरवगुण्ठिता रात्र्यः इति यदुच्यमानं वर्तते, इदं वेदस्य विषयः नास्ति, लौकिकः विषयः। क्वचित् काव्यप्रयोगः स्यात् वा इति चिन्तयामि। अजसाविति निषेधात्, निषेधाच्च, अपि च अजसौ इत्युक्तं खलु, एवं खलु। छन्दः अत्र नानुवर्तते इति कोऽपि वदति, तर्हि रात्र्यः इति तु बहुवचने जसः खलु विषयः वर्तते। अतः कथम् अत्र रात्रिशब्दात् ङीप् वक्तव्यः, सः तु वेदस्य खलु विषयः वर्तते, तदेव। किञ्च वेदेपि रात्र्यः इति प्रयोगः न स्यात्, वेदेपि कथं स्यात् खलु, तत्रापि न भवितुमर्हति खलु। कुतः? अजसि इत्युक्तं खलु, न वा? इत्याशङ्क्याः इति शङ्कां पुरस्कृत्य कथयति लोके त्विति। अस्तु, एतं पक्षम् एतं सर्वमपि बुद्धौ स्थापयामः। ततः पूर्वं यद् उदाहरणम् उक्तमस्ति मूलवेदस्य रात्रि व्यख्यदायति इति, तत्र रात्रि इति शब्दात् ङी प्रत्यये सति रात्रि, रात्रि इ सवर्णदीर्घे कृते सति रात्रि इति प्रयोगः सिद्धः भवति। समीचीनम्। इदानीं तत्र तदेव शङ्कां प्रति आगच्छन्तु। इत्याशङ्क्याः लोके त्विति, मूले पश्यन्तु, लोके तु कृदिकारादिति ङीषि अन्तोदात्तः इत्यस्ति। तु शब्दः अनुक्तसमुच्चयार्थः, एवं खलु। लोके जसि वेदे च इत्यर्थः, नाम जसि परतः लोके वेदे च यदि तथा प्रयोगः दृश्यमानः वर्तते, जसि परतः, एवं खलु। तर्हि तत्र तु कृदिकारादक्तिनः इति वार्तिकं यदस्माभिः स्त्रीप्रत्ययप्रकरणे पठितः, सः अत्र तेन वार्तिकेन प्रकृते ङीष् वर्तते, एवं खलु। व्याख्याता कथयति कृदिकारादिति राशदिभ्यां त्रिरिति, नाम रा अपि च षद् आभ्यां धातुभ्यां त्रि इति प्रत्ययः भवति। त्रिरिति व्युत्पत्तिपक्षे कृदिकारान्तः, कृत् इकार, नाम कृत् इति प्रत्ययः इकारान्तः विधीयते। कः सः? त्रि इति कृत् प्रत्ययः। सम्यक्। व्युत्पत्तिपक्षे तु सर्वतः अक्तिन्नर्थात् इति ङीषबोध्यः, नाम तेन ङीष् प्रत्ययः भवति। अतः तेन वेदे अपि जसि परतः, लोके अपि तत्र जसः प्रसङ्गे वा अन्यत्र वा तत्र ङीषि सति रात्री इति शब्दः सिद्धः भवत्येव। भेदः तु अस्ति। कः? वेदे यदुच्यते रात्रि व्यख्यदायति, तादृशेषु प्रयोगेषु तत्र पित्स्वरः अपेक्षितः, स्वरभेदः वर्तते, एवं खलु। अतः ङीषि सति तु अन्तोदात्तः स्वरः भवति। पिति सति अनुदात्तस्वरः भवति। तत्सर्वं स्वरविज्ञानम् अस्माभिः अग्रे पठनीयं वर्तते विस्तरेण, वैदिकीं प्रक्रियां समाप्य पठिष्यामः। अतः सोऽयं प्रकृते भेदः अस्ति। अतः लोके रात्र्यः इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति, परन्तु ङीपान ङीषा सिद्ध्यन्ति इति भावः।
किमपि नास्ति। कृतिकारादक्तिनः सर्वतोक्तिन्नर्थादित्येके इति सर्वम् अस्माभिः पूर्वं विस्तरेण पठितं वर्तते स्त्रीप्रत्ययप्रकरणे। अतः प्रकृते अवगमने क्लेशो नैव स्यात् इति अहं चिन्तयामि। समीचीनम्। अस्तु, ततः एतत् सूत्रगतः विशेषः अत्र सम्पन्नः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। नित्यम् इत्युक्त्वा मूलं पश्यामश्चेत् सूत्रं दृश्यते। नित्यं छन्दसि इति। तत्र नित्यमिति प्रथमान्तं भवति, छन्दसि इति सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति बह्वादिभ्यश्च इति वर्तते। बह्वादिगणः अस्माभिः सुष्ठुतया पूर्वं पठितः। अन्यतो ङीष् इत्यतः ङीष् इति च, ततः ङीष् इति चापि अनुवर्तते। सम्यक्। तदाह बह्वादिभ्य इति सूत्रार्थः द्रष्टव्यः। बह्वादिभ्यः छन्दसि विषये नित्यं ङीष्, नित्यतया ङीष् भवति इति भावः। पूर्वं मृदुः, मृद्वी, बहुः, बहुः, बह्वी इत्यादीनि रूपाणि विकल्पेन खलु साधितानि, तथा अत्र न इत्यस्ति। ततः अग्रे कथयति ननु आरम्भसामर्थ्यादेव नित्यत्वे सिद्धे नित्यग्रहणं व्यर्थम् इत्याशङ्क्याः। एवं खलु, सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति, अतः नित्यत्वं सिद्धं भवत्येव खलु। अतः नित्यग्रहणं व्यर्थम्। नित्यग्रहणम् उत्तरार्थम् इति मूले उक्तं खलु। नित्यग्रहणम् उत्तरसूत्रेषु तस्य अपेक्षा अस्ति एतदर्थम्। अस्तु, उदाहरणं पश्यामः। बह्वीषु हित्वा, यद्यपि अस्मात् विचारात् पूर्वम् उदाहरणमेव द्रष्टव्यमासीत्। अस्तु, चिन्ता नास्ति, विषयबोधः मुख्यः। तर्हि बह्वीषु हि त्वा इत्यस्ति। तर्हि तत्र बहु इति शब्दात् बह्वादिभ्यश्च इत्यनेन सूत्रेण विकल्पेन ङीष् इति क्रियते। अतः बहु इ बह्वी इति प्रयोगः तत्र सिद्धः भवति। सप्तमीविभक्तेः बहुवचने बह्वीषु इति। सम्यक् इत्यस्ति। इति एतावान् विशेषः एतत् सूत्रगतः सम्पन्नः। अग्रिमं सूत्रं पठामः। साक्षात् अव्यवहितम् अग्रिमं सूत्रम् अस्ति। अष्टाध्याय्यामपि भुवश्च व्याख्याता कथयति भुवः इति। सम्यक्। भुवः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। च इति च अव्ययपदं भवति। सम्यक्। तर्हि प्रकृते किं किम् अनुवर्तते इति चेत् नित्यं छन्दसि इति समग्रमपि सूत्रमत्र लभ्यते। वोतो गुणवचनात् इत्यतः उतः अन्यतो ङीष् इत्यतः ङीष् इति च अनुवर्तते। स्त्रियां प्रातिपदिकात् प्रत्ययः परश्चैते च सर्वेपि अधिकाराः यथावदत्रापि द्रष्टव्याः। मूले कथयति ङीष् स्यात् छन्दसि। छन्दसि ङीष् इति प्रत्ययः भवति। उदाहरणं किमस्ति? बिभ्वीति। सम्यक्। तत्र कथयति मूलात् रूपसिद्धिं स्मारयन् अस्ति ग्रन्थकारः। किं कथयति? विप्रसंभ्योड्वसंज्ञायाम् इत्यतः डुप् प्रत्ययान्तात् ङीष् इति अस्ति। डुप् प्रत्ययान्तः अयं विषयः, ततः ङीष् प्रत्ययः भवति इत्यस्ति। अतः वि प्र डु स्थाने उ इति भवति। क्षन्तव्यः, विभ्वी इत्यत्र खलु।
विभि प्रभि उभयत्रापि एतेन सूत्रेण एतद् अस्माभिः पूर्वं पठितमस्ति सूत्रम्। अतः वि भू डु प्रभु डु डित्वात् उलोपः भवति। प्रभ उ विभ उ विभु प्रभ उ प्रभु ङीष् भवति यण् भवति विभि प्रभि विभक्तिकार्ये कृते विभि प्रभि इति रूपं सिद्धं भवति इत्यस्ति। व्याख्याता कथयति ननु स्वयंभूः अत्रापि स्यादित्याशङ्क्याः डु प्रत्ययान्तमिति। मूले उक्तं खलु विप्रसम्भ्यः इति डु प्रत्ययान्तं सूत्रे अनुक्रियते। सूत्रे नाम प्रकृतसूत्रे एवं खलु भुवश्च एवं खलु तत्र डु प्रत्ययान्तः यः भु इति शब्दः वर्तते सः अत्र अनुक्रियते, तस्य अनुकरणमिति वर्तते। कुतः? व्याख्यानात्। अतः यः कोऽपि भूशब्दः अत्र न गृहीतुं न शक्यते एवं खलु। उतः इत्यनुवृत्तेः नाम वोतो गुणवचनात् इत्यतः उतः इति नाम ह्रस्व उकारान्तः एव अत्र ग्राह्यः इति भावः। स्वयंभू इति तु दीर्घः ऊकारान्तः भवति। विभु प्रभु इत्यत्र सर्वत्रापि ह्रस्वः उकारः खलु, अतः कारणात्। अग्रे कथयति तर्हि स्वयंभू इत्यत्र न भवति इति भावः। आम्, सः तु विषयः स्पष्टः। उवङादेशस्तु सौत्रः। आमां, नाम तर्हि उवङादेशः कृतः अस्ति खलु, तर्हि यदि तस्य अनुकरणं वर्तते नाम विप्रसम्भ्यो डोसंज्ञायाम् इत्यनेन यः उप्रत्ययः विहितः तस्य तेन सम्पन्नस्य प्रभु विभु इत्यत्र यः भु इति अस्ति तस्य इदम् अनुकरणम् अस्ति, तर्हि भुवश्च इत्यत्र उवङादेशः कथम्? यतः तेन तु उकारान्तस्य कस्यचित् शब्दस्य उकारान्तस्य धातोः खलु उवङादेशः भवति, तर्हि अत्र तु भू इति धातुरेव न सम्पन्नः, कथम् उवङादेशः इति चेत् सः तु सौत्रः भवति इति भावः। तदेव व्याख्यात्रापि एते विचाराः उच्यमानाः सन्ति। तत्र कथयति ननु डु प्रत्ययान्तात् अनुकरणे प्रमाणं किम् इत्यतः आह किमितः आह उत इति अनुवृत्तेरिति वोतो गुणवचनात् इति सूत्रात्। ननु तर्हि डु प्रत्ययान्तस्य घेन इति गुणे कृते भोः इति निर्देशः प्राप्नोति, नाम भोश्च इति खलु सूत्रं वक्तव्यं। तदा उमङादेशस्तु सौत्र इति। उमङादेशः प्रकृते सौत्रत्वात् साधुः सौत्रः मन्यः, नाम आर्षत्वम् अस्य अङ्गीकर्तव्यमिति भावः इति। सम्यक्। इदानीम् अग्रे प्रकृते वार्तिकमेकं पठ्यमानं वर्तते। व्याख्याता तत्र इङ्गितं करोति मुद्गला। मूलं पश्यामश्चेत् मुद्गला छन्दसि इति। तत्र आम्, इदं वार्तिकं तदेव कथयति व्याख्याता। आदौ पदच्छेदं पश्यामः। मुद्गलात् इति पञ्चमी विभक्तेः एकवचनं भवति, छन्दसि इति सप्तमी विभक्तेः एकवचनं भवति। व्याख्याता कथयति इन्द्रवरुण इति सूत्रस्थं वार्तिकमिदं, नाम भाष्ये पठितं वर्तते एवं खलु। अतः मुद्गलात् छन्दसि लिच्च इत्यपि अस्ति खलु वार्तिके, लित् च। तर्हि अर्थः कः भवति इति चेत् मुद्गल शब्दात् स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययः भवति, स च लित्वेन अतिदिश्यते, तस्मिन् लिद्वद्भावः अतिदिश्यते। अपि च मुद्गलशब्दस्य आनुकागमः अपि भवति। आनुकः विषये वयं जानीमः, तस्य आन् इति अवशिष्यते, अन्ये सर्वेपि गच्छन्ति इति संज्ञां प्राप्य। सम्यक्। अतः तत्र कथयति लिति इत्यानुक आकारस्योदात्तत्वम् एवं खलु। नाम लिति सति नाम लित्वम् अतिदिश्यति इति कृत्वा आनुकः यः आकारः तस्य उदात्तत्वं विधीयते। लित्स्वरः सः अग्रे पठिष्यते। सम्यक् उदाह्रियते। मूले पश्यन्तु रथीरभून् मुद्गलानि इति। मुद्गल इति शब्दात्
ईश् आनुक् मुद्गल आन् इ मुद्गलानि विभक्तिकार्ये कृते सति मुद्गलानि इति रूपं सिद्धं भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। सूत्रं भवति व्याख्याता इङ्गितं करोति दीर्घजिह्वी इत्युक्त्वा मूलं पश्यामश्चेत् दीर्घजिह्वी चच्छन्दसि इत्यस्ति। दीर्घजिह्वी इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। छन्दसि इति सप्तमी विभक्तेः एकवचनान्तं रूपम् इदं भवति। समीचीनं। तत्र व्याख्याता कथयति दीर्घजिह्वीति निपात्यते छन्दसि, एवं खलु। वेदे अयं शब्दः निपात्यते। तदेव मूले कथयति संयोगोपधत्वात् अप्राप्तः ङीष् विधीयते। व्याख्याता कथयति अप्राप्तो ङीष् इति केन स्वाङ्गाच्चोपसर्जनात् संयोगोपधात् इति सूत्रं पूर्वं पठितम् अस्ति खलु। अतः जिह्वी इति शब्दस्य संयोगोपधत्वं वर्तते इति कृत्वा प्रकृते तेन ङीष् न प्राप्यते इति कृत्वा एतेन विधीयते इति भावः। कथयति इति प्राप्नोति तत्र हि असंयोगोपधात् इति प्रतिषेधात्, नाम तस्मिन् सूत्रे एवं प्रतिषेधः कृतः वर्तते इति भावः, एवं खलु। ततः उदाहरणं पश्यामः। आसुरी वै दीर्घजिह्वी देवानां यज्ञवाट्। दीर्घजिह्वी इति रूपं तत्र साध्यते, एवं खलु। दीर्घा जिह्वा यस्याः, एवं खलु। दीर्घः इत्यस्य तु तदेव दीर्घ इति जायते, पुंवद्भावः भवति। स्त्रियाः पुंवद्भावः इत्यादिना स्वाङ्गाचोपसर्जनात् असंयोगोपधात् इत्यतः असंयोगोपधात् इति कारणात् प्रकृते ङीष् न प्राप्तः, अतः एतेन विहितः। एतावानेव विशेषः प्रकृते वर्तते सूत्रे। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति कद्रु इति विलिख्य मूलं पश्यामश्चेत् कद्रुकमण्डल्वोश्छन्दसि इति भवति तत्र सूत्रं। सम्यक्। तत्र आम् कद्रुश्च नाम प्रथमं पदं भवति कद्रुकमण्डल्वोः, षष्ठीविभक्तेः द्विवचनान्तं भवति। पञ्चम्यर्थे एषा षष्ठी। अस्तु। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। कद्रुश्च कमण्डलुश्च कद्रुकमण्डलू तयोः कद्रुकमण्डल्वोः। ऊतः इत्यतः ऊङ् इत्यनुवर्तते। स्त्रियां प्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः लभ्यन्ते। व्याख्याता कथयति ऊतः इत्यतः ऊङ् इति वर्तते। ततः कथयति कद्रुशब्दात् कमण्डलुशब्दाच्च स्त्रियाम् ऊङ् स्यात् छन्दसि, नाम वेदविषये गम्यमाने स्त्रियां प्रकृते ऊङ् इति प्रत्ययः भवति इति भावः। मूलेपि उक्तम् ऊङ् स्यात्। उदाहरणं कद्रूश्च वै कमण्डलूः। अतः कद्रु इति शब्दः मूलतः प्रकृते भवति। तस्मात् शब्दात् कद्रुकमण्डलोश्छन्दसि इत्यनेन ऊङ् इति प्रत्ययः भवति, सवर्णदीर्घः भवति, कद्रू इति जायते। सम्यक्। विभक्तिकार्ये कृते सति सस्यऋत्वविसर्गे सति कद्रूः इति भवति। एवं कमण्डलूः, कमण्डलू इति शब्दात् स्त्रीत्वविवक्षायाम् ऊङ् सति कमण्डलू, विभक्तिकार्ये कृते कमण्डलूः इति प्रयोगः प्रकृते सिद्धः भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे वार्तिकं प्रकृते वर्तते। तद् वार्तिकं वयम् अधुना पठामः। व्याख्याता इङ्गितं करोति गुग्गुलुमधु। सम्यक्। तत्र
आम् मूले पश्यामश्चेत् एवं भवति वार्तिकं गुग्गुलुमधुजतुपतयालूनामिति वक्तव्यम् इति येषां व्यत्ययेन छन्दसि स्त्रीत्वं छन्दसि स्त्रीत्वेनापि एते शब्दाः प्रयुज्यन्ते इति भावः अर्थः कः कति शब्दाः सन्ति अत्र गुग्गुलु मधु जतु पतयालु एते शब्दाः वर्तन्ते स्त्रीत्वविवक्षायाभ्यः स्त्रीप्रत्ययः ऊङ् इति भवति इति भावः गुग्गुलुशब्दात् ऊङि सवर्णदीर्घः सर्वत्र भवति गुग्गुलूः मधुशब्दात् ऊङि मधूः जतुशब्दात् ऊङि जतूः पतयालुशब्दात् ऊङि पतयालूः इति इमानि रूपाणि सिद्धानि भवन्ति व्याख्याता किं कथयति पश्यामः पतयालुशब्दः स्पृहि गृहि पतितै निद्रा तन्द्रा श्रद्धाभ्यालुचु इति पूर्वं सूत्रं पठितं खलु कृत्सु तत्र कथयति इत्यादिना आलुजन्तः आलुच् प्रत्ययान्तः अयं शब्दः भवति इति भावः सम्यक् अग्रे पूर्वमस्माभिः तद्धितेषु सूत्रं पठितं तत्सूत्रमिदानीं पठ्यमानं वर्तते यतः वयम् इदानीं तद्धिते प्रविशामः अधुना स्त्रीप्रत्ययप्रकरणानन्तरं तद्धितप्रकरणं खलु अष्टाध्याय्याम् अतः कृत्वा तत्र व्याख्याता इङ्गितं करोति अव्यया मूलं पश्यामश्चेत् अव्ययात्यपु इति भवति समीचीनं तर्हि एतत् सूत्रं पूर्वं पठितं वर्तते अव्ययात्यप भवति इहत्यः क्वत्यः इत्यादीनि उदाहरणानि तत्र अस्माभिः पठितानि आसन् इति भवन्तः स्मरेयुः तद् व्याख्याता कथयति व्याख्यातमपि त्यवनुवृत्तिप्रदर्शनार्थं स्मारितम् इदं सूत्रम् इति भावः अस्तु वार्तिकम् अस्ति आविष्ट्यस्योपसङ्ख्यानं छन्दसि एवं खलु नाम अव्ययात्यप इत्यत्र इदं वार्तिकं पठितं वर्तते अत्र एकं वार्तिकमपि पठितमासीत् भवन्तः स्मरेयुः किं तद् अमेः क्व तसित्रेभ्य एव नाम एभ्यः एव त्यप इति प्रत्ययः भवति इति भावः एवं खलु तत्र तद् व्याख्याता कथयति नाम अव्ययात्यप इत्यत्र अमेः क्व त्रसित्रेभ्यः इति नियमात् अप्राप्तः शैषिकस्त्यब्विधीयते क्व आविष्ट्य इत्यत्र तर्हि अत्र मूलशब्दः कः मूलशब्दः कः आविश इति शब्दः वर्तते ततः त्यप्रत्ययः भवति ष्टुनाष्टुः इत्यनेन तकारस्य टकारः भवति आविष्ट्य इति भवति कोऽर्थः आविर्भूतम् आविष्ट्यम् आविष्ट्य इत्यस्य कः अर्थः आविर्भूतं परन्तु वेदे इदमुच्यते एवं खलु अग्रे कथयति ह्रस्वात् तादौ इति षत्वम् आविस् इति शब्दः भवति मूलतः कः आविस् इति शब्दः अस्मिन् विचारे आविसशब्दविषये अपि सूक्ष्मतया अस्माभिः तद्धितेषु विचारितं वर्तते तकारस्य ष्टुत्वं तच्च उक्तमेव सम्यक् मूले उदाहरणमुक्तं खलु आविष्ट्यो वर्धते इति सम्यक् इदानीं शुद्धे तद्धितप्रपञ्चे वयं प्रविष्टाः स्मः इतः परं समग्रेपि चतुर्थाध्याये तद्धितचर्चा एव भविष्यति पञ्चमाध्याये अपि तद्धितचर्चा एव भविष्यति यतः चतुर्थे पञ्चमे च अध्याये स्त्रीप्रत्ययानन्तरं तद्धितप्रपञ्चनमेव वर्तते इति भावः अस्तु अग्रे कथयति अस्तु व्याख्याता तु ठकोपवाद इति कथयति परन्तु ततः पूर्वं सूत्रमारब्धं वर्तते मूले छन्दसि ठञ् इति अस्ति तत्र छन्दसि इति सप्तम्यन्तं भवति ठञ् इति प्रथमान्तं भवति वर्षाभ्यष्ठक् इत्यतः अस्मात् सूत्रात् वर्षाभ्यः इति प्राप्नोति इति अनुवर्तते पदं शेषे शैषिकेषु वयं प्राप्ताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः प्रकृते लभ्यन्ते सम्यक् ततः आम्
कथयति ठकोपवाद इति मूले उक्तं खलु वर्षाभ्यष्ठकोपवादः वर्षाभ्यष्ठक् इति प्राप्तस्य सम्यक् अग्रे कथयति ननु ठञ् ठको ठक् ठयोः को विशेषस्तत्राह स्वरे भेदः स्वरे भेदो भवति भोः इति उच्यते इत्यस्ति अतः वार्षिकं न स्वरे स्वरे कः भेदः तत् कथयति व्याख्या ठञ् कृते ङ् इत्यादिनित्यम् इति आद्युदात्तत्वं ठगितु सति कितः इत्यनेन कितः इति सूत्रमग्रे स्वरप्रपञ्चे पठिष्यते इत्यनेन अन्तोदात्तत्वं स्यात् इति भावः इति अस्ति विशेषः वार्षिकम् इति ठस्य एकः नाम ठ इत्यस्य स्थाने इकादेशः भवति अतः वार्षिकम् अतः वार्षिकम् इत्यत्र अन्तोदात्तत्वार्थं नैव आद्युदात्तत्वार्थं प्रकृते ङितः ठञः विधानं कृतं वर्तते इति भावः एवं किल ततः व्याख्याता अग्रे कथयति उत्तरार्थ इति परन्तु मूले उत्तरार्थ इति विषयः अग्रे आगमिष्यति अस्तु सूत्रमस्ति अग्रे तत् पठनीयमस्ति आदौ सूत्रमस्ति मूले वसन्ताच्च वसन्तात् इति पञ्चमी विभक्तेः एकवचनं च इति अव्ययपदं भवति छन्दसि ठञ् इति समग्रमपि सूत्रमत्र अनुवर्तते शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र लभ्यन्ते सम्यक् ततः ठञ् स्यात् छन्दसि इति उक्तं नाम वसन्त इति शब्दात् छन्दसि ठञ् इति प्रत्ययः भवति वासन्तिकं सम्यक् वसन्त ठस्य इकादेशः भवति विभक्तिकार्ये कृते सति वासन्तिकम् इति खलु सिद्ध्यति सम्यक् अग्रिमं सूत्रं पश्यामः अस्मिन् सूत्रे तावानेव विशेषः हेमन्ताच्च अव्यवहितं साक्षात् अग्रिमं सूत्रमस्ति हेमन्तात् पञ्चम्यन्तं च इति अव्ययपदम् अनुवृत्तयः छन्दसि ठञ् इति अनुवर्तते शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वं पूर्वदेव अत्रापि लभ्यते तर्हि वसन्तशब्दात् छन्दसि ठञ् इति प्रत्ययः भवति हैमन्तिकम् इति सम्यक् कथयति उत्तरार्थ इति मूले उक्तं खलु योगविभाग उत्तरार्थः नाम एकमेव सूत्रं कुतः न कृतं किं वसन्तहेमन्ताभ्यां च इति कुतः नोक्तम् इति चेत् अग्रे हेमन्तशब्दस्य एव अनुवर्तनं भवतु तदर्थम् अत्र योगविभागः कृतः वर्तते इति भावः तानि च अग्रिमाणि सूत्राणि अस्माभिः तत्र अष्टाध्याय्यां पठितानि एव सन्ति नाम अष्टाध्याय्यां दृश्यन्ते एव कौमुद्यां च तद्धितप्रकरणे पठितानि एव सन्ति तद्धितप्रकरणं च समग्रमपि प्रायशः अष्टाध्यायी क्रमानुसारेण एव व्याख्यातं वर्तते तच्च अस्माभिः अनुपदमेव सुष्ठु पठितम् उत्तरार्थ इति नाम क्व सर्वत्राणचतलोपश्चैत्येतदर्थः तदस्माभिः पठितं कथयति तत्र हि अस्य एव अनुवृत्तिर्यथा स्यात् वसन्तस्य मा भूत् तदर्थं योगविभागः सूत्रकारेण अतीव विचिन्त्य कृतः वर्तते इति भावः समीचीनम् इदानीम् अग्रे तद्धितप्रकरणे पूर्वं पठितं सूत्रं पुनः पठ्यमानं वर्तते छन्दसः विषयः इति कारणात् शौनकादिभ्यश्छन्दसि सम्यक् व्याख्याता इङ्गितं कुर्वन् अस्ति शौनकादिभ्यः इति तत्र पञ्चम्यम् अस्ति छन्दसि इति सप्तम्यन्तम् अस्ति व्याख्याता अग्रे कथयति काश्यपकौशिकाभ्यां ऋषिभ्याणिनिः इति वर्तते नाम तस्य अनुवर्तनं भवति तदा हणिनिरिति मूले द्रष्टुं शक्नुमः तत्र णिनिः प्रोक्ते अर्थे अस्ति खलु प्रोक्ते तेन प्रोक्तम् इत्येतस्मिन् अर्थे णिनि प्रत्ययो भवति छाणोरपवादः इति कथयति प्रोक्ते व्याख्याता कथयति तेन प्रोक्तम् इत्येतस्मिन् अर्थे इति भावः तच्छ प्रत्ययस्य अण् प्रत्ययस्य यथा यथं प्राप्तस्य अयम् अपवादो भवति इति भावः सम्यक् ततः
उदाहरणं साधयामः। व्याख्याता कथयति शौनकी इति मूलं पश्यामश्चेत् शौनकेन प्रोक्तम् अधीते शौनकिनः, शौनकी इति तु अग्रे अग्रे आगमिष्यति विषयः, शौनकिनः। सम्यक्, तर्हि प्रकृते आम्, शौनक इति शब्दात् शौनकादिभ्यश्छन्दसि इत्यनेन सूत्रेण णि प्रत्ययः भवति। शौनक इन् इति तस्य अवशिष्यते, शौनक इन् भत्वात् अकारलोपः भवति यस्य इत्यनेन शौनकिन् इति शब्दः जायते। शौनकी, शौनकिनौ, शौनकिनः इत्यादीनि रूपाणि भवन्ति। ततः शौनकादिः गणः खलु, तत्र वाजसनेय इति शब्दः अपि वर्तते। अतः वाजसनेय इति शब्दात् तृतीयान्तात् वाजसनेयं वाजसनेयेन प्रोक्तमधीते इत्येतस्मिन् विषये इनि प्रत्ययान्ततया वाजसनेयिनः इति शब्दः सिद्धः भवति। वाजसनेयिन् इति नान्तं खलु अत्र वयं शब्दस्वरूपं प्राप्नुमः। अतः तस्य रूपाणि वाजसनेयी, वाजसनेयिनौ, वाजसनेयिनः इति इमानि रूपाणि भवन्ति। ततः अग्रे छन्दसि किम् इति कथयति। शौनकीया शिक्षा, शौनकेन प्रोक्ता शिक्षा शौनकीया, नाम तत्र वृद्धाच्छः इति छप्रत्ययः भवति इति भावः। सम्यक्, इति एतावान् विशेषः प्रकृते वर्तते। ततः अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति इङ्गितम् अत्र करोति। द्व्यचः इत्युक्त्वा मूलं पश्यामश्चेत् द्व्यचश्छन्दसि इति। तत्र द्व्यचः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, छन्दसि इति सप्तम्यन्तं भवति। द्वौ अचौ यस्मिन् सः द्व्यच्, तस्मात् द्व्यचः, एवं विग्रहः कर्तव्यः। एवं खलु तृतीये एव पादे स्मः, परन्तु 50-उत्तरशततमम् इदं सूत्रं वर्तते। तत्र मयटः विषयः प्रसङ्गः प्रवर्तते, तस्य विकारः इत्यस्य च। अतः तस्य विकारः इत्यतः इति सूत्रं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वाय एते सर्वेपि अत्र आयान्ति। अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति मयड् वैतयोर्भाषायामभक्ष्याच्छादनयोः इति सूत्रं पूर्वं पठितं खलु। ततः प्रकृते मयट् इत्यनुवर्तते। कथयति इत्युक्तेः वेदे, नाम मयट् वैतयोर्भाषायां, नाम भाषायां तौ भवतः, इत्युक्तेः वेदे अप्राप्तौ विधीयते, नाम वेदेन प्राप्तः अयं मयट्, अतः विधीयते। विकारे मयट् स्यात् इति तत्र अर्थः उक्तः। उदाहरणं किं? शरमयं बर्हिः, नाम शरस्य विकारः। शर इति द्व्यच्छकः शब्दः वर्तते, अतः द्व्यचश्छन्दसि इत्यनेन मयट् इति प्रत्ययः भवति। मयटः मय इति अवशिष्यते। शरमय टित्वस्य फलं दर्शयति अग्रे। किं? यस्य पर्णमयी जुहूः। अतः पर्णशब्दात् मयट्, मयटष्टित्वात् टिड्ढाणयद्वयसजिनेन ङि भवति, पर्णमयी इति रूपं सिद्धं भवति, विभक्तिकार्यादिकं च कृत्वा। सम्यक्, इति विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति नो त्वत्, मूले पश्यामश्चेत् नो त्वद्वर्धबिल्वात् इति दृश्यते सूत्रं। तत्र आम्, सूत्रे न इति प्रथमं पदं भवति अव्ययभूतम्। उत्वद्वर्धबिल्वात् इति पञ्चमी विभक्तेः एकवचनान्तम् इदं च पदं भवति। सम्यक्, तस्य विकारः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते अत्र सर्वेपि अनुवर्तन्ते। प्रकृते मयड् वैतयोर्भाषायामभक्ष्याच्छादनयोः इत्यतः मयड् इत्यनुवर्तते। द्व्यचश्छन्दसि इति च सूत्रं प्रकृते अनुवर्तते। व्याख्याता किं किं कथयति इति पश्यामः।
मूले तु साक्षात् उदाहरणानि एव दत्तानि सन्ति। कथयति उकारवतः। अस्य विग्रहः न कृतः खलु मया। न उत्वद् उत्वर् उत्वद् उत्वद्वर्धबिल्वात् उत्वद्वर्धबिल्वात् सम्यक् मया उच्चार्यमाणमस्ति खलु। तर्हि उत्वाञ्च वर्धश्च बिल्वश्च त्रयः शब्दाः अत्र वर्तन्ते। उत्वत् वर्ध बिल्व एतेषाम् इतरेतरयोगद्वन्द्वः वर्तते। उकारः अस्य अस्ति इति उत्वान्, अथवा उत् अस्य अस्ति इति उत्वान् इति वक्तव्यं। तसौ मत्वर्थः इति भत्वा तत्र पदकार्यं न भवति, उद्वान् इति न भवति इति भावः। अस्तु। आम्, अतः एतादृशः सूत्रार्थः जायते। पश्यन्तु, उकारवतः प्रातिपदिकात् वर्ध्रबिल्वशब्दाभ्याञ्च मयण स्यात्। मयट् इति प्रत्ययः न भवति। उकारवान् किञ्चन प्रातिपदिकं द्व्यच्कं यदि अस्ति, अपि च वर्ध्र इति शब्दः अस्ति, सः तु द्व्यच्कः अस्ति एव, बिल्व इति शब्दः अस्ति, सोऽपि द्व्यच्कः अस्ति एव इति कृत्वा आभ्याम् उभाभ्यामपि मयट् इति न भवति इति भावः। सम्यक्। द्व्यचच्छन्दसि प्राप्तः प्रतिषिध्यते, भवतु, सम्यक्। तत्र मौञ्जं शिक्यं, मौञ्जम् इति उदाहरणं। मुञ्जस्य विकारः मौञ्जं, मुञ्जस्य विकारः तद् शिक्यः यः भवति सः मौञ्जम् इति उच्यते। मुञ्जशब्दात् औत्सर्गिकः अण् अर्थात् प्राप्तः, परन्तु नैव, नाम मयट् अत्र प्राप्तः, परन्तु अस्य निषेधद्वारा नोत्वद्वर्ध्रबिल्वात् इति निषेधकारणात् प्रकृते पुनः उत्सर्गिकः अण्, औत्सर्गिकः अण् प्रवर्तत एव इति भावः। एवं खलु। ततः मूले किम् उदाहरणमस्ति अग्रे? वर्ध्रं चर्म। वर्ध्रं किं भवति? चर्म। तस्य विकारः वार्ध्रीरज्जुः। कथयति वर्ध्रशब्दात् औत्सर्गिकः अण् टिढ्ढण इति ङी, नाम तद् मयट् प्राप्तः तस्य विकारः इत्यस्मिन् अर्थे, परन्तु प्रकृतसूत्रेण नोत्वर्ध्र इत्यादिसूत्रद्वारा निषेधः क्रियते, पुनः औत्सर्गिकः अण् अत्र सावकाशः भवति इति भावः। तस्य विकारः इत्यनेनैव सः औत्सर्गिकः अण् अत्र विधीयते। सम्यक्। बिल्वशब्दः अस्ति बैल्वो यूपः इति। एवं खलु। बिल्वस्य विकारः बैल्वः इति उच्यते। सम्यक्। बिल्व इति शब्दात् प्रकृते तदेव द्व्यच्कः इति कृत्वा तस्य विकारः इत्येतस्मिन् अर्थे मयट् प्राप्तः, परन्तु प्रकृतसूत्रेण तस्य निषेधः कृतः, पुनः औत्सर्गिकः अण् एव भवति। बैल्वः यूपः इति भवति इति भावः। सम्यक्। इदानीं अनुवृत्तिसौकर्याय पूर्वं पठितं सूत्रं प्रकृते स्मार्यते। किं तद् मूले पश्यामश्चेत् सभायायः, सभा इति शब्दात् य इति प्रत्ययः भवति, सभ्यः इति रूपम् अस्माभिः पूर्वं तत्र साधुः इत्येतस्मिन् अर्थे प्राग्द्वितीयप्रकरणे प्रयोगः पठितः आसीत् इति भवन्तः स्मरेयुः इति अहं भावयामि। अग्रिमसूत्रे सभा इति शब्दस्य अनुवर्तनमपेक्षितमिति कृत्वा इदं सूत्रमत्र पठितम्। अग्रे सूत्रं वर्तते, व्याख्याता अपि च मूलकारः अपि पठति, ढश्छन्दसि इति। तत्र आम्, सूत्रस्य पदच्छेदं पश्यामश्चेत् ढः इति प्रथमान्तं पदं भवति, छन्दसि इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र सभायायः इत्यस्मात् सूत्रात् सभायाः इति अनुवर्तते, तत्र साधुः इत्यस्य च अधिकारः अत्र अर्थस्य वर्तते। प्रत्ययः परश्च
ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति सर्वमत्र अनुवर्तते। व्याख्याता सूत्रार्थं कथयन्नस्ति सप्तम्यन्तात् सभाशब्दात् ढस्साध्वर्थे, सभा इति शब्दात् ढ प्रत्ययः भवति साध्वर्थे इति कथयति। सम्यक्। अतः तत्र सभेयो युवा वेदे अयं प्रयोगः भवति। सभायां साधु इति विग्रहः भवति, सभः शब्दात् ढ प्रत्ययः, ततः आयनेयिनीयः फडगजगां प्रत्ययादिनाम् इत्यनेन सूत्रेण एयादेशः तस्य भवति, सभा एया। ततः सभा इत्यत्र विद्यमानः यः आकारः तस्य लोपः भवति, सभेय इति रूपम् अत्र सिद्धं भवति। सम्यक्। ततः अग्रिमं सूत्रमधुना पठनीयं वर्तते। व्याख्याता तु मध्ये पङ्क्ति प्रविश्य तत्रत्यं ततः विषयारम्भं कुर्वन्नस्ति। वयं सूत्रस्य आरम्भं यथाक्रमं कुर्मः। सूत्रं भवति अग्रे भवेच्छन्दसि इति। चतुर्थे पादे तदेव ढश्छन्दसि इत्यतः साक्षात् अग्रिममेव इदं सूत्रं भवति। सम्यक्। तत्र भवे इति सप्तमीविभक्तेः एकवचनान्तं भवति, छन्दसि इति अपि सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र साधुः इति अनुवर्तते, साधुः इत्यनुवर्तते। प्राग्हितात्यतित्यतः यत् इत्यनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति च सर्वम् अनुवर्तते। सूत्रार्थः उच्यते सप्तम्यन्तात् भवार्थे यत्, सप्तम्यन्तात् भवार्थे यत् इति प्रत्ययः भवति। अतः प्रकृते आम् उदाहरणं मेध्याय च मेध्याय च विद्युत्याय च इत्यस्ति। तर्हि मेध्याय मेधायां भवम् इति विग्रहे सति मेधः इति शब्दात् भवे छन्दसि इत्यनेन सूत्रेण यत् इति प्रत्ययः भवति, यस्य चेत्यनेन आलोपः भवति। मेध्य मेध्या विभक्तिकार्यकृते मेध्याय इति रूपं तत्र सिद्धं भवति। मेध्याय इति चतुर्थी विभक्तेः एकवचने वर्तते। विद्युत्याय च विद्युति भवं, विद्युत् इति शब्दात् प्रकृते भवे छन्दसि इत्यनेन यत् इति प्रत्ययः भवति। विद्युत् य विद्युत्या, ततः चतुर्थी विभक्तेः एकवचने विद्युत्यम् इति रूपं सिद्धं भवति। सम्यक्। ततः अणादिनाञ्चेति किं कथयति मूले यथा यथं शैषिकाणाम् अणादिनां घादिनाञ्च अपवादः अयं यत्, कः यत् भवे छन्दसि इत्यनेन यः कृतः वर्तते यत् इति। व्याख्याता कथयति तत्र भवः इति प्राप्तानाम्। अतः शैषिकानाम् अणादिनां घादिनां च सर्वेषामपि नाम अयं यत् अपवादः भवति इति भावः। अस्तु। अग्रे कथयति पक्षे तेऽपि भवन्ति सर्वविधीनां छन्दसि वैकल्पिकत्वात्। सर्वे विधयश्छन्दसि विकल्प्यन्ते इति अस्ति खलु सिद्धान्तः प्रसिद्धः। अतः पक्षे एतेऽपि भवन्ति, अयं यत् अपि भवति इति भावः। सम्यक्। तद्यथा मुञ्जवान् नाम पर्वतः इति। अत्र मुञ्जवान् इति भवति प्रयोगः यः साधनीयः। मुञ्जवति भवः इति विग्रहे तत्र भवः इत्येतस्मिन् अर्थे भवेत् छन्दसि इत्यनेन सूत्रेण वस्तुतः यत् प्रत्ययः भवेत्, परन्तु शैषिके अर्थे अत्र औत्सर्गिकः अण् इति प्रत्ययः भवति। मुञ्जवत् अण् णित्वात् आदिवृद्धिः मौञ्जवत् अमौञ्जवत् मौञ्जवत
मुञ्जवान् नाम पर्वतः तत्र भवः मौञ्जवतः प्रयोगः कः साधनीयः मौञ्जवतः इति इत्यस्ति। ततः अग्रे कथयति सोमस्य इव मौञ्जवतस्य भक्षः। मौञ्जवतस्य नाम प्रयोगः अपि अत्र प्रदर्शितः वर्तते, वैदिकः प्रयोगः एषः वर्तते। अतः सोमस्य इव मौञ्जवतस्य भक्षः इति अत्र प्रयोगः अयं साध्यते। अतः अयं सैद्धान्तिकः विषयः अत्र विचारितः। नाम सर्वे विधयश्छन्दसि विकल्प्यन्ते इति सिद्धान्तं पुरस्कृत्य अयं विषयः अत्र प्रवर्तते इति भावः। यदपि भवति अपि घादयः शैशिकाः अन्येपि भवन्ति, अणादयः अपि भवन्ति इति भावः, यथा यथं प्रयोगं दृष्ट्वा। अग्रे कथयति आचतुर्थसमाप्तेश्छन्दोऽधिकारः। एवं खलु भवेत् छन्दसि, तत्र 10+100तमं सूत्रं खलु इदम्। अतः इतः आरभ्य चतुर्थस्य अध्यायस्य समाप्तिं यावत् छन्दसः अधिकारो भवति। अतः तत्र भावे च इति अन्तिमं सूत्रं वर्तते अत्र प्रकरणे। 44उत्तरशततमं सूत्रं तावत्पर्यन्तम् इदानीं प्रायशः क्रमशः इमानि सर्वाणि अपि सूत्राणि उच्यमानानि वर्तन्ते। अग्रिमं सूत्रं पश्यामः। तत्र पाथो नदीभ्याम् इति अस्ति, परन्तु मूले पाथो नदीनाम् इति दृश्यते। वस्तुतः पाथो नदीनाम् इति नास्ति खलु, पाथो नदीभ्याम् इत्यस्ति। प्रायः पाठभेदः इति वा अथवा लेखनदोषः इति वा अत्र द्रष्टव्यः। वस्तुतः प्रसिद्धः पाठः तु नदीभ्याम् इत्येव वर्तते। अन्यत्रापि नदीभ्याम् इत्यत्रैव दृश्यमानं वर्तते। पाथो नदीभ्याण्ड्यण् इति भवति अग्रिमं सूत्रं। पाथो नदीभ्याम् इति पञ्चम्यन्तं, ड्यण् इति प्रथमान्तं भवति। पाथस् च नदी च, नाम पाथस् इति शब्दः भवति। अतः पाथो नद्यौ ताभ्यां पाथो नदीभ्याम् इति विग्रहः अवगन्तव्यः। साक्षात् उदाहरणं मूले प्रदत्तं वर्तते। वयं तावता सूत्रार्थमपि पश्यामः। व्याख्याता कथयति सप्तम्यन्ताभ्याम् आभ्यां, तत्र सप्तम्यान्ताभ्याम् इति कुतः इति चेत् तत्र तत्र साधुः इत्यतः तत्र इत्यनुवर्तते, भवेत् छन्दसि इति तु अस्ति एव, अतः अयमर्थः लभ्यते इति चिन्तयामि। सप्तम्यन्ताभ्याम् आभ्यां भवार्थे ड्यण् स्यात्, ड्यण् इति प्रत्ययः भवति इत्यर्थः। सम्यक्। ततः पाथसीति, नाम तत्र उदाहरणं सूत्रार्थः स्पष्टः खलु। सप्तम्यन्ताभ्याम् आभ्यां भवार्थे ड्यण् स्यात्, ड्यण् इति प्रत्ययः भवति, डित् अस्ति णित् च अस्ति, तस्य य इति अवशिष्यते। सम्यक्, समीचीनं। ततः उदाहरणं पश्यन्तु। तमुत्वा पाथो वृषा इति अस्ति उदाहरणं। पाथो जलं, पाथः पाथसि पाथांसि एवं स्यात् इति चिन्तयामि। कबन्धम् उदकं पाथः इत्यमरात्, सत्यं सत्यं, पाथः इति नपुंसकलिङ्गे जलार्थे। अतः अमरकोशे तथा अस्ति। पाथोऽन्तरिक्षम् इति वृत्तिः, वृत्तौ एवम् अन्यः अपि तत्र अर्थः दृश्यते इति भावः, एवं खलु। तर्हि पाथस् इति एतस्मात् ड्यण् इति प्रत्ययः भवति, डित्वात् टेर् लोपः भवति, अतः अस् इति गच्छति, पाथ्य विभक्तिकार्ये कृते सति पाथ्यः इति भवति। समीचीनं। ततः चनो दधीत नाद्यो गिरो मे, नदीशब्दात् अत्र ड्यण् भवति, आदिवृद्धिरपि भवति।
पाथशब्दे तु पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः अवगन्तव्या, यतः आदौ एव तत्र आकारः अस्ति। पाथसि भवः पाथ्यः, सम्यक्। नद्यां भवः नाद्यः इति अत्र मन्त्रद्वये यः पाथ्यः इति प्रथमे मन्त्रांशे प्रयोगः कृतः, किञ्च नाद्यः इति द्वितीयमन्त्रांशे प्रयोगः कृतः, तस्य व्युत्पत्तिं विग्रहं दर्शितवान् तावदेव। पाथसि भवः पाथ्यः, नद्यां भवः नाद्यः इत्येवं रीत्या। सम्यक्। तर्हि एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च अस्माकं क्रमे वैदिकी प्रक्रिया इत्याख्यस्य ग्रन्थस्य इत्याख्यस्य प्रकरणस्य तत्र चतुर्थस्य अध्यायस्य प्रथमः पाठः सम्पन्नतां गतः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।